श्रीदामोदराष्टकम् दामोदराष्टकम् सच्चिदानन्दरूपम् सच्चिदानन्द रूपम् गोकुले भ्राजमानम् ईशोदाभियोमानम् परामृष्टमत्यन्ततो धृत्य गोप्या रुदन्तम् मुहुर्नेत्रयुग्मम् मृजन्तम् कराम्भोजयु तङ्कनेत्रम् मुहश्वासकम्प त्रिरेखाङ्कण्ठस्थितग्रैव दामोदरम् भक्तिबद्धम् इति दृक्स्वलीलाभिरानन्दकुण्डे स्वघोषम् निमज्जन्तमाख्यापयन्तम् तदीयेषिताज्ञेषु भक्तेर्जितत्वम् पुनः प्रेमतस्थम् शतावृत्तिवन्दे वरं देव मोक्षम् न मोक्षावधिम् वा न चान्यम् वृणेहं वरेषदपीह इदम् ते गोपालबालम् सदा मे मनस्या इदन्ते मुखाम्भोजमत्यन्तनीलैरुतम् कुन्तलैः स्निग्धरक्तैश्च गोप्या मुहुश्चुम्बितं बिम्बरक्ताधरम् मे मनस्याविरास्ताम् अलम् लक्षलाभैः नमो देव दामोदरानन्त विष्णो प्रसीद प्रभो दुःखजालाब्धिमग्नम् कृपा दृष्टिवृष्ट्यातिदीनम् बतानुगृहाणे क्ष माम् अज्ञमेध्यक्षिदृश्यः कुबेरात्मजौ बद्धमूर्त्यैव यद्वत् त्वया मोचितौ भक्तिभाजौ कृतौ च तथा प्रेम भक्तिं स्वकं मे प्रयच्छ न मोक्षे ग्रहो मे सिदामोदरेह hmm. नमस्ते स्तु दाम्ने स्फुरद्दीप्ति धाम्ने त्वदीयो दरायाथ विश्वस्य धाम्ने नमो राधिकायै त्वदीयप्रियायै नमो नन्तालीलाय देवाय तुभ्यं नमो नन्तालीलाय देवाय तुभ्यं इति श्रीमद्पद्मपुराणे दामोदराष्टकं सम्पूर्णम्